नमो नमः महोदय। नमो नमः। अस्तु। हरि ओम। नमो नमः। नमो हरि ओम। नमः रजनीकांत महोदय। नमो नमः। अस्तु विनय महोदय प्रारंभं कुर्मः। हाँ, हरि ओम। एका सूचना वर्तते, आप सभी के लिए एक सूचना है। सम्मानीय अतिथि हमारे बीच पधार चुके हैं। अतिथयः समागतवन्तः। भवन्तः सर्वेपि म्यूट् कुर्वन्तु। यथा निर्देशं भवन्तः माइक ऑन कुर्वन्ति तावत्पर्यन्तं कृपया माइक ऑन मा कुर्वन्तु, म्यूट् एव भवेत्। अस्तु, अशोक महोदयः प्रारभताम्। वन्दे वाणी विनायकौ। अद्य अस्माकं बौद्धिकसत्रमस्ति। पूर्वे काचित् सूचनाः सन्ति। सर्वे यस्मिन् समये स्वप्रस्तुतिं कुर्वन्ति छात्राः, तो तस्मिन् समये स्वकीय वीडियो उद्घाट्य एव प्रस्तुतिं करणीयं। कारणं यदा अस्माकं मुखं न दृश्यते तर्हि ज्ञायते सर्वे म्यूट् कृत्वा इतः ततः भ्रमन्तः सन्ति, बौद्धिकसत्रं चलति केवलम्। अतः स्वकीय वीडियो उद्घाट्य उपवेष्टुं शक्यते। माइक म्यूट् कृत्वा स्थातव्यम्। नमः सर्वेभ्यो। उत्तर प्रदेश संस्कृत संस्थानेन सञ्चालितायाः ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन सद्य भाषा शिक्षण कक्षाणां माध्यमेन एतत् बौद्धिकसत्रं समाचर्यते। एतस्य अंतर्गते विद्वद्व्याख्यानम् आयोजितं वर्तते। अत्र परम सौभाग्येन समागताः मुख्य अतिथयः श्रीमन्तः चक्रधर मेहरे महोदयः उपस्थितः अस्ति। अस्य कार्यक्रमस्य प्रणेतारः उत्तर प्रदेश संस्कृत संस्थानस्य मान्य निदेशकाः। समग्र संभाषण योजनायाः पर्यवेक्षणं यः करोति तादृश योजना सर्वेक्षिके डॉक्टर चंद्रकला साक्या महोदय यस्य नेतृत्वे शिक्षणमिदं प्रचलति तादृश सुधीष्ट कुमार मिश्र महाभागः प्रशिक्षण समन्वये कक्षा प्रबंधने च ये निरन्तरम् अस्माकं मार्गदर्शनं कुर्वन्ति तादृशः धीरज मैठाणी महाभागः, दिव्यरंजन महोदयः, सुश्री राधा इत्येते महाभागाः अस्माकम् अस्मिन् बौद्धिक सत्रे सहयोगी रूपेण विनय शुक्ल महोदयः, इतोपि डॉक्टर सत्यप्रकाश मिश्र महाभागः, आत्मीयः भ्रातरः भगिन्याश्च। सर्वं विदितमेव अस्मद् ऋषि परंपरा यत् कस्यचित् कार्यक्रमस्य शुभारंभे इति वदति वयम् आदौ मंगलाचरणं सरस्वती वंदनां वा कृत्वा शिक्षा क्षेत्रे यत्किमपि कुर्मः तस्य प्रारम्भं कुर्मः। तो तस्मिन्नेव क्रमे मंगलाचरणाय रजनीकांत मिश्र महोदयस्य आह्वानं करोमि। रजनीकान्तः आगत्य मंगलाचरणं करोतु इति। रजनीकांत। हरि ओम। नमो नमः। ओम हरि ओम। गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वशो मम आहम जानि गर्भधम त्वमजासि गर्भधम्। ॐ स्वस्ति स्वस्ति न इन्द्रो वृद्धसर्वाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षर्यो वरिष्ठनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहत्स्वा मरुतः पृशनिमातरः शुभं जावानो विदधे खुजगमयः अग्निजिह्वा मनवः सूरचक्षुषो विश्वेनो देवा अवसागमन्यः भद्रं कर्णेभिः शूरयामदेव भद्रं वशेमाशभ्रियजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनु ब्रिवशेमहि देवहितं जदायुः शतमिन्नु शरदुवन्ति देवा यद्रानस्कराजर्षम् तनूनाम पुत्रासो जत पितरो भवन्ति मानो
मध्यारिखताज्ग्रबन्तोः अदितिद्योरदितिरन्तरिक्षमदित् माता श पिता श पुत्रः विश्वे देव अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम् सर्वेभ्यो नमो नमः। धन्यवादः रजनीकान्त महोदयः। अनन्तरम् आगतानाम् अतिथीनां वचोभिः स्वागतं कर्तुम् अदिति गुप्ता भगिनीम् आह्वयामि। अदिति भगिनी नमो नमः आगच्छतु। महोदय। वीडियो उद्घाट्य एव करणीयं प्रस्तुति स्वकीयं। स्वागतगीतं वदिष्यति एषा भगिनी। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरुगिरिवाडभाषायां त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतामेतद् इयं मङ्गलमयी बेला। दिनं नो धन्यताम् एतद् इयं मङ्गलमयी बेला। वयं यत् भावुका एते त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। न किञ्चित् भावना भक्ति न काचित् साधना शक्ति। न किञ्चित् भावना भक्ति न काचित् साधना शक्ति। परं श्रद्धा समञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। त्वदीयं स्वागतं कुर्मः। धन्यवाद महोदय। स्वागतम्। इदानीं समागतानाम् अतिथिचरणानां परिचयाय वाचिकम् अभिनन्दनं च कर्तुं प्रशिक्षकवर्यं विनय शुक्ल महोदयम् आह्वयामि। अतिथिपरिचयं कारयतु इति। विनय महोदयः। धन्यवादः महाभागाः। महाभागाः अत्र आमुखपटले समागतानां सर्वेषां स्वागतं व्याहरामि। अस्माकं समक्षे विद्यमानाः सन्ति अस्माकं आहूताः अतिथिमहाभागाः, ये च केन्द्रीय संस्कृत विश्वविद्यालयस्य देहली मुख्यालयस्य शिक्षाशास्त्र विभागे सहायकाचार्य पदे विराजमानाः सन्ति। इतोपि एते महाभागाः तत्र अधिकारित्वेन अपि
शोभन्ते तादृशानाम् अतिथिमहाभागानाम् आमुखपटले अहं स्वागतं व्याहरामि। एते महाभागाः नैके शास्त्रे कृतभूरि परिश्रमाः यथा वयं सर्वेपि जानीमः तत्र अस्माकं शास्त्रेषु अपि निगदितं भवति, निगदितमस्ति अपि। तत्र विदुषां कथं वयं जानीमः तस्य विद्वता इति विषये सम्यक्तया प्रतिपादितमपि एते महाभागाः कृतभूरि परिश्रमाः। एतेषां नाम एव सर्वं वयं ज्ञातुं शक्नुमः। एते महाभागाः अस्माकं प्रार्थनां मुरलीकृत्य अत्र समागताः सन्ति। आचार्याः उत्तरप्रदेश संस्कृत संस्थानम् 31 डिसेम्बर् मासस्य 31 दिनाङ्के 19+6 तमे वर्षे स्थापितं संस्थानम् उत्तरप्रदेश सर्वकारेण। अत्र कोरोना कालादारभ्य प्रायः 50,000 छात्राः अध्ययनं कृतवन्तः। 30,000 छात्राः उत्तीर्णतां गताः, प्रमाणपत्रं प्राप्तवन्तः। इतोपि तदानीम् आरभ्य अद्यावधि पर्यन्तम् अहर्निशं प्रातः 8 आरभ्य रात्रि 9 पर्यन्तम् ऑनलाइन माध्यमेन सरल भाषा संस्कृतं भाषा शिक्षण कक्षा प्रचलति। इतोपि संस्थानेन बालानां वर्धनाय, बालानां प्रतिभा विकासाय तत्र विविध योजनाः तत्र चाल्यन्ते। यथा प्रतिभा खोज पुरस्कार इत्यादिकम्, IAS PCS छात्राणां कृते आधिकारिक कौशल विकासनार्थं IAS PCS इत्यस्य कोचिंग अपि दीयते। गृहे गृहे संस्कृतं नाम तत्र योजना अपि चलति। एतादृशाः बहव्यः योजनाः संस्थानेन सञ्चालितम्। अत्र एषा 20 दिनात्मिका कक्षा। तत्र छात्राः सोत्साहं भागं गृह्णन्ते, अध्ययनमपि कुर्वन्ति। द्वितीयस्तरमपि अस्य विद्यते। प्रथमचक्रे छात्राः अध्ययनं कुर्वन्ति, द्वितीयचक्रे प्रविश्य व्याकरण इत्यादिकम् अंशान् अपि पठन्ति। एते छात्राः 20 दिवसेषु अध्ययनं विधाय अन्तिमदिवसे परीक्षामपि यच्छन्ति। परीक्षायाम् उत्तीर्णतां गताः छात्राः प्रमाणपत्रं प्राप्य द्वितीयचक्रे प्रविशन्ति। संस्थानस्य अहर्निशम् उपलब्धिं वयं दृष्ट्वा एवं वक्तुं शक्नुमः, अहर्निशं सेवामहे इति भावनया अत्रत्याः प्रशिक्षकाः, कर्मचारिणः, अधिकारिणः, अस्माकं समन्वयगणः नित्यप्रतिदिनं संस्कृत क्षेत्रे यथा उक्तिरस्ति तत्र इष्टिकां विना मृत्तिकां विना रचयेम संस्कृत भवनं, तर्हि तादृशं भवनम् अत्र वयं सर्वेपि निर्माणं कर्तुम् उद्युक्ताः। अत्र एतादृश्याः योजनायां भवतां
हार्दिकं स्वागतं करोमि। नमो वाकम् अहं विरमामि। धन्यवादः। धन्यवादः विनय महोदयः। संस्थानस्य विषये विनय महोदयेन सम्पूर्ण विवरणम् उक्तम्। अथ च गीतमाध्यमेन संस्थानस्य विषये वक्तुं दुर्गेश नन्दिनी भगिनीम् आह्वयामि। संस्थानगीतिका माध्यमेन संस्थानस्य विषये किञ्चित् वर्णनं करोतु इति। दुर्गेश नन्दिनी भगिनी। आं महोदय जी, नमो नमः। दुर्गेश नन्दिनी। अहं मुम्बईनगरे निवसामि। अहम् एका गृहिणी अस्मि। भवतां समक्षे अहं संस्थानगीतिकां प्रस्तौमि। श्रुतिसारभारविचारहारं ग्राहयत् प्रतिपलमलम् निज संस्कृतिं जनमोहिनी संवर्धयत् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरम् भवभूति पंचमवेद भारत भाव भावन चंदिरम् कवि कालिदास कला कलापं दर्शयत् कवि संश्रितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् प्राकृतकवित्वविकासकं मृदुपालिकाव्यविभावकम् पुरुषार्थपथसंसर्जकं प्रादेशिकं गुरुदर्शकम् भाषाप्रसारणधर्मलीनमलौकिकं बुधभावितम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् योगप्रयोगपुरोहितादिसुराष्ट्रवैभवरक्षकम् निद्रानिमीलितचक्षुषां द्रुतमेव नेत्रविमोचकम् साहित्यदर्शनमूलभित्तिनवीनकविगुणशोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् श्रुतिसारभारविचारहारं ग्राहयत् प्रतिपलमलम् निज संस्कृतिं जनमोहिनी संवर्धयत् कविकुलकलम् ऋषिमुनिमहापुरुषादिभूषित संस्कृतं जनयत् श्रुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमाद्भुतम् उत्तरप्रदेशजमाद्भुतम्। धन्यवाद महोदय जी। धन्यवादः भगिनी। अनन्तरम् अत्र निरन्तर अध्ययनरताः ये छात्राः सन्ति, कक्षासु ते किं किं प्राप्तवन्तः, तेषाम् अनुभवः किं, स्व अनुभवं वक्तुम् इदानीं भूमिका भगिनीम् आह्वयामि। आगत्य स्वकीय कक्षायाः अनुभवं वदतु। भूमिका अग्रवाल भगिनी। सर्वेभ्यः नमो नमः। मम नाम भूमिका अग्रवाल अस्ति।
अहं संस्कृत विषये स्नातकोत्तर उपाधिं प्राप्तवती, परन्तु पूर्वं मम सामर्थ्यं संस्कृत संभाषणे सम्यक् न अस्ति। अहम् आधुनिक तकनीक विकास द्वारा तथा उत्तर प्रदेश संस्कृत संस्थान लखनऊ द्वारा संचालित सतत ऑनलाइन द्वितीय स्तरीय संस्कृत शिक्षण कक्षां स्वीकरोमि। सम्भाषणे मम गति शनैः शनैः वर्धते। अधुना किञ्चित् किञ्चित् संस्कृत सम्भाषणं करोमि। माननीय मुख्यमंत्री योगी आदित्यनाथस्य कृपया उत्तर प्रदेश संस्कृत संस्थानेन ऑनलाइन संस्कृत कक्षाः सर्वत्र प्रतिमासं सञ्चाल्यते। बहवः जनाः संस्कृतम् ऑनलाइन कक्षामाध्यमेन पठन्ति। मम प्रशिक्षकः डॉक्टर सत्यप्रकाश मिश्र सरलतया अस्मान् पाठयन्ति। संस्थानस्य एतत् शिक्षणकार्यम् अतिसराहनीयम्। अहं संस्कृतं किमर्थं पठेयम्? अहं संस्कृतभाषाम् आत्मसन्तुष्टर्थं भारतीयसंस्कृति रक्षार्थं च पठामि। संस्कृतभाषां प्राचीनभाषा वैज्ञानिकभाषा अस्ति। देशे विदेशे च जनाः संस्कृतभाषां पठन्ति। अहं संस्कृते वस्तूनां जानामि। अहं संस्कृतभाषाव्यवहारं किञ्चित् किञ्चित् करोमि। मम संस्कृतज्ञाने मम आत्मविश्वासे वर्धते च। संस्कृताय मम जीवनम् अस्ति। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः भगिनी। इदानीं गीतं वक्तुम् अहं शशि कपूर महोदयम् आह्वयामि। शशि महोदय आगत्य स्वकीयगीतं प्रस्तौतु इति। जी, अहं महोदय। सर्वेभ्यो नमो नमः। वीडियो उद्घाट्य यदा कुर्वन्ति चेत् इतोपि सम्यक् भविष्यति। मम नाम शशि कपूर अस्ति। अहं भवतां समक्षं संस्कृतगीतं प्रस्तुतं करोमि। जीवने तु भवतु संस्कृतं, चिन्तनेऽपि भवतु संस्कृतं। जीवने तु भवतु संस्कृतं, चिन्तनेऽपि भवतु संस्कृतं। कृपया हि सुरभारत्या सर्वत्र भवतु संस्कृतं। संस्कृतं वदन्तु सदा, संस्कृतं लिखन्तु सदा। सम्यक्ता भूरि सोऽपि संस्कृतं पठन्तु सदा। संस्कृतं श्रुण्वन्तु सदा, संस्कृतं जानन्तु सदा। सर्वजनैः सह आनन्देन संस्कृतं ब्रुवन्तु सदा। भूरि पठाम, भूरि लिखाम, भूरि स्मराम, भूरि गयाम। जीवने तु भवतु संस्कृतं, चिन्तनेऽपि भवतु संस्कृतं। संस्कृत गंगा प्रवहति सदा, देवोऽपि संस्कृतं कथयति सदा। देशे विदेशे समस्त राष्ट्रे संस्कृत भाषा गुंजति सदा। वारं वारं हि परमामः, वारं वारं हि पूजयामः। जीवने तु भवतु संस्कृतं, चिन्तनेऽपि भवतु संस्कृतं। कृपया हि सुरभारत्या सर्वत्र भवतु संस्कृतं। जीवने तु भवतु संस्कृतं, चिन्तनेऽपि भवतु संस्कृतम् इति शुभम्। धन्यवादः महोदय। स्वागतं शशि महोदयः। अनन्तरं राधा अवस्थी भगिनीम् आह्वयामि, आगत्य स्वकीय अनुभवं वदतु इति। राधा भगिनी, हरि ओम्।
नास्ति किं राधा अस्ति भगिनी? अस्तु, अनन्तरं विकास शुक्लमहोदयम् आह्वयामि। विकास महोदय आगत्य स्वस्य गीतं वदतु। विकास शुक्लमहोदयः स्वकीयगीतं प्रस्तौतु इति। सर्वेभ्यः नमो नमः। मम नाम विकास शुक्लः। मम प्रशिक्षकः श्रीमते अशोकमिश्रमहोदयः बहु सरलतया पाठयति। इदानीम् अहम् एकं भवतां समक्षे गीतं प्रस्तौमि। किञ्चित् त्रुटिः अस्ति, यदि भविष्यति तर्हि भवतां सर्वेभ्यः क्षमा करिष्यति। शूरा वयं धीरा वयं वीरा वयं श्रोतराम् गुणशालिनो बलशालिनो जयगामिनो नितराम्। शूरा वयं धीरा वयं वीरा वयं श्रोतराम् गुणशालिनो बलशालिनो जयगामिनो नितराम्। दृढमानसा गतलालसा प्रियसाहसाः सततम् जनसेवका अतिभावुका शुभचिन्तका नियतम्। शूरा वयं धीरा वयं वीरा वयं श्रुतराम् गुणशालिनो बलशालिनो इतराम्। धनकामना सुखवासना न च वञ्चना हृदये ऊर्जस्वला वर्चस्वला अतिनिश्चला विजये। शूरा वयं धीरा वयं वीरा वयं श्रुतराम् गुणशालिनो बलशालिनो जयगामिनो नितराम्। गतभीतयो धृतनीतयो दृढशक्तयो निखिलाः यामो वयं समराङ्गणं विजयार्थिनो बाला। शूरा वयं धीरा वयं वीरा वयं श्रुतराम् गुणशालिनो बलशालिनो जयगामिनो नितराम्। जगदीश हे परमेश हे सकलेश हे भगवन् जय मा